अरुणा करुणा तरंगे ताखे धृत पाशांकुश बाणचापहस्ता अणिमा देवेरा वृतांगमयोखे रहमित्येव विभावये भवानी। ओं ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपात्यते बहुलेषु च सैन्येषु खेयितेषु सुरेश्वर ततकोपराधीन चेता शुंभ प्रतापवान् उद्यगं सर्वसैन्यानां दैत्यनामादिदेशः अद्य सर्वबले दैत्य षटशीतिरुदायुधा कम्बूनां चतुरशीति निर्ज्यान्तो सबलैर्वृताः कोटिवीर्याणि 50 सुराणां कुलानवे शतं कुलानि धूम्राणां निर्गच्छन्तो ममाज्ञया कालोकादौर्दामूर्ज्या कालोकेयास्तथा सुरा युद्धाय सज्जा निर्जान्तु आज्ञया तुरिता मम इत्याज्ञप्य सुरपति शुंभ भैरव शासन निर्जगाम महासैन्य सहस्रैर्बहुर्भिर्वृतः आयन्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणां ज्वासन्यपूरयामास धरणी गगनान्तरं ततः सिंहमहानाद मतीव कृतवान् नृप घण्टास्वनेन तन्नाद मम्बिका च वमृह्ययत् धनुर्ध्या सिंहघण्टान नादापुरी तदिङ्मुखः ननार्तेर्भीषणैर्काले जिज्ञे विस्तारिताननः तं निनादमुपसृत्य दैत्यसैन्यः चतुर्दिश देवी सिंहः तदा काले सरसैर्परिवारित एतस्मिन्नन्तरे भूप विनाशाय सुरतिशा भवाय मरसिंहानां अतिवीर्यबलान्वितः